श्रीजगन्नाथस्तोत्रम्। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे। मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा। किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय। दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे। मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने। बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च। नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा। किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय। दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे। मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने। बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च। नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा। किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय। दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ। नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत्। किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। जगदानन्दकन्दाय प्रणतार्तहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। रत्नाकरस्तव गृहं गृहिणी च पद्मा किं देयमस्ति भवते पुरुषोत्तमाय। अभीरवामनयनाहृतमानसाय दत्तं मनो यदुपते त्वरितं गृहाण। भक्तानां भयप्रदो यदि भवेत् किं तद्विचित्रं प्रभो। कीटोऽपि स्वजनस्य रक्षणविधा वेकान्तमुद्वेजितः। ये युष्मच्चरणारविन्दविमुखा स्वप्नेऽपि नालोचकास्तेषामुद्धरणक्षमो यदि भवेत् कारुण्यसिन्धुस्तदा। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। या त्वरा द्रौपदी त्राणे या त्वरा गजमोक्षणे मय्यार्ते करुणामूर्ते सा त्वरा क्व गता हरे। मत्समोपातकी नास्ति त्वत्समो नास्ति पापहा। इति विज्ञाय देवेश यथा योग्यं तथा कुरु। इति श्रीजगन्नाथस्तोत्रं सम्पूर्णम्।